श्रीगुरुभ्यो नमः हरिः ओम्। अद्य पूर्वोच्चरित एवं गुणविशेषणविशिष्टायाम् शुभतिथौ अस्मद्गुरुवन्तर्गत समस्तपूर्वाचार्यान्तर्गत समस्ततत्त्वाभिमानिदेवतान्तर्गत हनुमद्भीममध्वाभिन्न भारतीयरमणमुख्यप्राणान्तर्गत श्रीभूदुर्गोपासितचरण श्रीविजयप्रदयोगालक्ष्मीनृसिंहात्मक श्रीहयवदनरङ्गविठ्ठल गोपीनाथप्रेरणया श्रीहयवदनरङ्गविठ्ठल गोपीनाथप्रीत्यर्थम् यथाशक्ति यथावति ब्रह्मसूत्रपठनपुरस्सरम् अर्चनाख्यम् कर्म करिष्ये। ओम् श्रीगुरुभ्यो नमः हरिः ओम्। नारायणम् गुणैः सर्वैरुदीर्णम् दोषवर्जितम् नेयम् गम्यम् गुरुश्चापि नत्वा सूत्रार्थ उच्यते। हरिः ओम्। ओम् ओम् अथातो ब्रह्म जिज्ञासा। ओम् ओम् जन्माद्यस्य यतः। ओम् ओम् शास्त्रयोनित्वात्। ओम् ओम् तत्त्वसमन्वयात्। ओम् ओम् ईक्षतेर्नाशब्दम्। ओम् ओम् गौणश्चेन्नात्र शब्दात्। ओम् ओम् तन्निष्ठस्य मोक्षोपदेशात्। ओम् ओम् हेयत्वावचनाच्च। ओम् ओम् स्वाप्ययात्। ओम् ओम् गतिसामान्यात्। ओम् ओम् श्रुतत्वाच्च। ओम् ओम् आनन्दमयोऽभ्यासात्। ओम् ओम् विकारशब्दान्येति चेन्न प्राचुर्यात्। ओम् ओम् तद्धेतु व्यपदेशाच्च। ओम् ओम् मान्त्रवर्णक्रमे वचिगीयते। ओम् ओम् नेतरोनुपपत्तेः। ओम् ओम् भेरव्यपदेशाच्च। ओम् ओम् कामाच्च नानुमानापेक्षा। ओम् ओम् अस्मिन्नस्य च तद्योगम् शास्ति। ओम् ओम् अन्तस्तद्धर्मोपदेशात्। ओम् ओम् भेरव्यपदेशाच्चान्यः। ओम् ओम् आकाशस्तल्लिङ्गात्। ओम् ओम् अत एव प्राणः। ओम् ओम् ज्योतिश्चरणाभिधानात्। ओम् ओम् छन्दोभिधानान्येति चेन्न तथा चेतोर्पणनिगदात् तथा हि दर्शनम्। ओम् ओम् भूतादिपादव्यपदेशोपपत्तेश्चैवम्। ओम् ओम् उपदेशभेदान्येति चेन्न उभयस्मिन्नप्यविरोधात्। ओम् ओम् प्राणस्तथानुगमात्। ओम् ओम् नवक्तुरात्मोपदेशादिति चेत् अध्यात्मसम्बन्धभूमाख्यस्मिन्। ओम् ओम् शास्त्रदृष्ट्या सूपदेशो वामदेववत्। ओम् ओम् जीवमुख्यप्राणलिङ्गान्येति चेन्न उपासात् त्रैविध्यात् आश्रितत्वादिह तद्योगात्। ओम् इति श्रीमद्ब्रह्मसूत्रेषु प्रथमाध्यायस्य प्रथमः पादः। ओम् ओम् सर्वत्र प्रसिद्धोपदेशात्। ओम् ओम् विवक्षितगुणोपपत्तेश्च। ओम् ओम् अनुपपत्तेस्तु न शारीरः। ओम् ओम् कर्मकर्तृव्यपदेशाच्च। ओम् ओम् शब्दविशेषात्। ओम् ओम् स्मृतेश्च। ओम् ओम् अर्भकोकत्वात् तत्त्वोपदेशाच्च नेति चेन्न निचायत्वादेवं व्योमवश्च। ओम् ओम् सम्भोगप्राप्तिरिति चेन्न वैशेष्यात्। ओम् ओम् अताचराचरग्रहणात्। ओम् ओम् प्रकरणाच्च। ओम् ओम् गुहाम् प्रविष्टौ आत्मानो हि तद्दर्शनात्। ओम् ओम् विशेषणाच्च। ओम् ओम् अन्तरूपपत्तेः। ओम् ओम् स्थानादिव्यपदेशाच्च। ओम् ओम् सुखविशिष्टाभिधानादेव च। ओम् ओम् श्रुतोपनिषत्कगत्यभिधानाच्च। ओम् ओम् अनवस्थितेरसम्भवाच्च नेतरः। ओम् ओम् अन्तर्यामिधदैवादिषु तद्धर्मोपदेशात्। ओम् ओम् न तस्मार्थमतद्धर्मापिलापात्। ओम् ओम् शारीरश्च उभयेऽपि भेदेनैनमधीयते। ओम् ओम् अदृश्यत्वादिगुणको धर्मोक्तेः। ओम् ओम् विशेषणभेदव्यपदेशाभ्याम् च नेतरौ। ओम् ओम् रूपोपन्यासाच्च। ओम् ओम् ऐश्वानरः साधारणशब्दविशेषात्। ओम् ओम् स्मर्यमाणमनुमानम् स्यादिति। ओम् ओम् शब्दादिभ्योऽन्तः प्रतिष्ठानान्येति चेन्न तथा दृष्टुपदेशादसम्भवात् पुरुषविधमपि चैनमधीयते। ओम् ओम् अतएव न देवता भूतम् च। ओम् ओम् साक्षादप्यविरोधम् जैमिनिः। ओम् ओम् अभिगत्येरित्याश्मरथ्यः। ओम् ओम् अनुस्मृतेर्बादरिः। ओम् ओम् सम्पत्तेरिति जैमिनिस्तथा हि दर्शयति। ओम् ओम् आमनन्ति चैनमस्मिन्। ओम् ओम् इति श्रीमत्कृष्णद्वैपायनकृतब्रह्मसूत्रेषु प्रथमाध्यायस्य द्वितीयः पादः। ओम् ओम् जिह्वाध्यायतनम् स्वशब्दात्। ओम् ओम् मुक्तोपसृप्यव्यपदेशात्। ओम् ओम् नानुमानमथच्छब्दात्। ओम् ओम् प्राणभृच्च। ओम् ओम् भेदव्यपदेशात्। ओम् ओम् प्रकरणात्। ओम् ओम् सत्यदनाभ्याम् च। ओम् ओम् भूमा सम्प्रसादादध्युपदेशात्। ओम् ओम् धर्मोपपत्तेश्च। ओम् ओम् अक्षरमम्बरान्तधृतेः। ओम् ओम् सा च प्रशासनात्। ओम् ओम् अन्यभावव्यावृत्तेश्च। ओम् ओम् ईक्षितकर्मव्यपदेशात् सह। ओम् ओम् दहर उत्तरेभ्यः। ओम् ओम् गतिशब्दाभ्याम् तथा हि दृष्टम् लिङ्गम् च। ओम् ओम् दतेश्च महिम्नोऽस्यास्मिन्नुपलब्धेः। ओम् ओम् प्रसिद्धेश्च। ओम् ओम् इतरपरामर्शात् इति चेन्न असम्भवात्। ओम् ओम् उत्तराच्चेदाविर्भूतस्वरूपस्तु। ओम् ओम् अन्यार्थश्च परामर्शः। ओम्
ओम अल्पश्रुतेरिति चेत् तदुक्तम् ओम अनुकृतेस्तस्य च ओम अपि स्मर्यते ओम शब्दारेव प्रमितः ओम हृद्यपेक्षया तु मनुष्याधिकारत्वात् ओम तदुपद्यति बादरायणः सम्भवात् ओम विरोधकर्मणीति चेन्नानेक प्रतिपत्तेर्दर्शनात् ओम शब्द इति चेन्नाथ प्रभवात् प्रत्यक्षानुमानाभ्याम् ओम अतएव च नित्यत्वम् ओम समाननाम रूपत्वाच्च अवृतावप्यविरोधो दर्शनात् स्मृतेश्च ओम अध्वादिषु असम्भवादनधिकारम् जैमिनिः ओम ज्योतिषि भावाच्च ओम भावन्तु बादरायणोऽस्तिः ओम शुगश्च तदनादरश्रवणात् तदाद्रवणात् सूच्यते ओम क्षत्रियत्वावगरेश्च उत्तरत्र तैतरर्थेन लिङ्गात् ओम संस्कार परामर्शात् तदभावाभिलापाच्च ओम तदभावनिर्धारणे च प्रवृत्तेः ओम श्रवणाध्ययनार्थ प्रतिषेधास्पतेश्च ओम कंपनात् ओम ज्योतिर्दर्शनात् ओम आकाशोऽर्थान्तरत्वादि व्यपदेशात् ओम सुषुप्त्युत्क्रान्त्योर्भेदेन ओम पत्यादिशब्देभ्यः ओम इति श्रीकृष्णद्वैपायनकृत ब्रह्मसूत्रेषु प्रथमाध्यायस्य तृतीयपादः ओम आनुमानिकमप्येकेषामिति चेन्न शरीररूपकविन्यस्य गृहीतेर्दर्शयति च ओम सूक्ष्मं तु तदर्हत्वात् ओम तदधीनत्वादर्थवत् ओम नेयत्वावचनाच्च ओम वदतीति चेन्न प्राज्ञो हि ओम प्रकरणात् ओम त्रयाणामेव चैवमुपन्यासप्रश्नश्च ओम महद्वच्च ओम तमसवदविशेषात् ओम ज्योतिरुपक्रमात् तदाह्यधीयते एके ओम कल्पनोपदेशाच्च मध्वादिपदविरोधः ओम न संख्योपसंग्रहादपि नानाभावादितरेकाच्च ओम प्राणादयो वाक्यशेषात् ओम ज्योतिषेकेषामसत्यन्ये ओम कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः ओम समाकर्षात् ओम जगद्वाचित्वात् ओम जीवमुख्यप्राणलिङ्गादिति चेत् तद्व्याख्यातम् ओम अन्यार्थं तु जैमिनिः प्रश्नव्याख्यानाभ्यामपि चैवमेके ओम वाक्यान्वयात् ओम प्रतिज्ञासिद्धेर्लिङ्गम् आश्वरथ्यः ओम उत्क्रमिष्यतेवं भावादित्योडलोमिः ओम अवस्थितेर्काशकृत्स्नः ओम प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् ओम अभिध्योपदेशाच्च ओम साक्षाच्च उभयाम्नानात् ओम आत्मकृतेः परिणामात् ओम योनिश्च हि गीयते ओम एतेन सर्वे व्याख्याताः ओम इति श्रीमद्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु प्रथमाध्यायस्य चतुर्थपादः श्रीगुरुभ्यो नमः हरिः ओम स्मृत्यनवकाशदोषप्रसंग इति चेन्न अन्यस्मृत्यनवकाशदोषप्रसंगात् ओम इतरेषाञ्चानुपलब्धेः ओम एतेन योगप्रत्युक्तः ओम न विलक्षणत्वात् अस्य तथात्वं च शब्दात् ओम दृश्यते तु ओम अभिमानिकपरेशस्तु विशेषानुगतिभ्याम् ओम दृश्यते च ओम असदिति चेन्न प्रतिषेधमात्रत्वात् ओम अपि तु तत्प्रसंगारसमञ्जसम् ओम न तु दृष्टान्तभावात् ओम स्वपक्षदोषाच्च ओम तर्का प्रतिष्ठानादपि अन्यथा अनुमेयम् इति चेत् एवमपि अनिर्मोक्षप्रसङ्गः ओम एतेन शिष्टा परिग्रह अपि व्याख्याताः ओम भोक्तापत्तेन विभागश्चेत् स्याल्लोकवत् ओम तदनन्यत्वम् आरम्भणशब्दादिभ्यः ओम भावे चोपलब्धेः ओम सत्त्वाच्चावरस्य ओम असद्व्यपदेशान्येति चेन्न धर्मान्तरेण वाक्यशेषात् ओम युक्तेः शब्दान्तराच्च ओम पटवच्च ओम यथा प्राणादिः ओम इतरव्यपदेशात् हिताकरणाद्दोषप्रसक्तिः ओम अधिकन्तु भेदनिर्देशात् ओम अस्मादिवच्च तदनुपपत्तिः ओम उपसंहार दर्शनान्येति चेन्न क्षीरबद्धिः ओम देवादिपदविलोके ओम कृष्णप्रसक्तिः निर्वयमत्व शब्दगोपो वा ओम श्रुतेस्तु शब्दमूलत्वात् ओम आत्मनि चैवं विचित्राश्च हि ओम स्वपक्षदोषाच्च ओम सर्वोपेताच्च तद्दर्शनात् ओम विकरणत्वान्येति चेत् तदुक्तम् ओम न प्रयोजनवत्वात् ओम लोकवत्वलीला कैवल्यम् ओम वैषम्य निर्घण्येन सापेक्षत्वात् तथा हि दर्शयति ओम न कर्म अविभागादिति चेन्न अनादित्वात् ओम उपपद्यते चाप्युपलभ्यते च ओम सर्वधर्मोपपत्तेश्च ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु द्वितीयाध्यायस्य प्रथमपादः ओम रचनानुपपत्तेश्च नानुमानम् ओम प्रवृत्तेश्च ओम पयोम्बुपच्चेत् तत्रापि ओम व्यतिरेकानवस्थितेश्च अनपेक्षत्वात् ओम अन्यत्राभावाच्च नतृणादिवत् ओम अभ्युपगमेऽपि अर्थाभावात् ओम पुरुषाश्मवति चेत् तथापि ओम अंगित्वानुपपत्तेः ओम अन्यथान्वितो च दिशक्तिवियोगात् ओम विप्रतिषेधाच्च असमञ्जसम् ओम महद्दीर्घवद्वारस्वपरिमण्डलाभ्याम् ओम उभयतापि न कर्मातस्तदभावः ओम समवाय अभ्युगमाच्च साम्यादनवस्थितेः ओम नित्यमेव च भावात् ओम रूपादिमत्वाच्च विपर्यो दर्शनात्
ओम उभयता च दोषात् ओम अपरिग्रहाच्च अत्यन्तमनवेक्षा ओम समुदाय उभय हेतुकेऽपि तदप्राप्तिः ओम इतरेतर प्रत्ययत्वादित्येन उत्पत्तिमात्रनिमित्तत्वात् ओम उत्तरोत्पादे च पूर्वनिरोधात् ओम असति प्रतिज्ञोपरोधो योगपद्यमन्यथा ओम प्रतिसंख्या निरोधा प्राप्तिरविच्छेदात् ओम उभयता च दोषात् ओम आकाशे च विशेषात् ओम अनुस्मृतेश्च ओम नासतो दृष्टत्वात् ओम उदासीनानामपि चैवं सिद्धिः ओम नाभाव उपलब्धेः ओम वैधर्म्याच्च न स्वप्नादिवत् ओम नभावोनुपलब्धेः ओम क्षणिकत्वाच्च ओम सर्वथानुपपत्तेश्च ओम नैकस्मिन् असम्भवात् ओम एवञ्च आत्माकार्ष्ण्यम् ओम न च पर्यायाद प्रविरोधो विकारादिभ्यः ओम अंत्यावस्थितेश्च उभय नित्यत्वादविशेषात् ओम पत्युरसामञ्जस्यात् ओम सम्बन्धानुपपत्तेश्च ओम अधिष्ठानानुपपत्तेश्च ओम कारणवच्चेन्न भोगादिभ्यः ओम अन्तवत्वम् असर्वज्ञता वा ओम उत्पत्त्यसम्भवात् ओम न च कर्तुः करणम् ओम विज्ञानादिभावे वा तदप्रतिषेधः ओम विप्रतिषेधाच्च ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु द्वितीयाध्यायस्य द्वितीयः पादः ओम नवियदश्रुतेः ओम अस्तितु ओम गौण्यसम्भवात् ओम शब्दाच्च ओम स्याच्चैकस्य ब्रह्मशब्दवत् ओम प्रतिज्ञाहानिर्वितरेकात् शब्देभ्यः ओम यावद्विकारन्तु विभागो लोकवत् ओम एतेन मातरिश्वा व्याख्यातः ओम असम्भवत्तु सतोनुपपत्तेः ओम तेजोतस्तदाख्याः ओम आपः ओम पृथिव्यधिकाररूपशब्दान्तरादिभ्यः ओम तरभिद्यानादेव तु तल्लिङ्गात्सः ओम विपर्ययेन तु क्रमोतु उपपद्यते च ओम अन्तरा विज्ञानमनसि क्रमेण तल्लिङ्गादित्येन अविशेषात् ओम चराचर व्यपाश्रयस्तु स्यात् तद्व्यपदेशो भाक्तस्तद्भावभावित्वात् ओम नात्मा श्रुतेः नित्यत्वाच्च ताभ्यः ओम ज्ञोत एव ओम युक्तेश्च ओम उत्क्रान्तिगत्या गतीनाम् ओम स्वात्मनाचोत्तरयोः ओम नानुरतच्छ्रुतेर्चेन्न इतराधिकारात् ओम शब्दोन्मानाभ्याम् च ओम विरोधश्चन्दनवत् ओम अवस्थितवैशेष्यादित्येन्न अभ्युपगमाद्रतिः ओम गुणाद्वा लोकवत् ओम इतरेको गन्धवत् तथा च दर्शयति ओम पृथुगुपदेशात् ओम तद्गुणसारत्वात् तद्व्यपदेशप्राज्यवत् ओम यावदात्मभावित्वाच्च न दोषस्तद्दर्शनात् ओम पुंस्त्वादिवत्तस्य ततोऽभिव्यक्तियोगात् ओम नित्योपलब्ध्यनुपलब्धिप्रसङ्गोऽन्यतर वान्यथा ओम कर्ता शास्त्रार्थवत्वात् ओम विहारोपदेशात् ओम उपादानात् ओम व्यपदेशाच्च क्रियायां निर्देश विपर्ययः ओम उपलब्धिवत् अनियमः ओम शक्ति विपर्ययात् ओम समाद्यभावाच्च ओम यथा च दक्षोभयथा ओम परात्तु तत्श्रुतेः ओम कृत प्रयत्नापेक्षस्तु विहित प्रतिषेधावैयत्यादिभ्यः ओम अंशो नाना विपरेशाधीनता चापि दाशिकतवत्वादित्वमधीयते के ओम अंतर्वर्णात् ओम अपि स्मर्यते ओम प्रकाशादिवन्नैवं परः ओम स्मरन्ति च ओम अनिज्ञापरिहारो देहसम्बन्धात् ज्योतिरादिवत् ओम असन्ततेश्च वितिकतः ओम आभास एव च ओम अदृष्टा नियमात् ओम अभिसन्ध्यादिष्वपि चैवम् ओम प्रदेशादित्येन अन्तर्भावात् ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु द्वितीयाध्यायस्य तृतीयः पादः ओम तथा प्राणाः ओम गौण्यसम्भवात् ओम प्रतिज्ञानुपरोधाच्च ओम तत्राक्षतेश्च ओम तत्पूर्वकत्वाद्वाचः ओम सप्तगतिर्विशेषरत्वाच्च ओम हस्तादयस्तु स्थितेतो नैवम् ओम अणमश्च ओम श्रेष्ठश्च ओम नवायुक्रिये बदृगुपदेशात् ओम चक्षुदादिवत्तु तत्सह शिष्यादिभ्यः ओम अकरणत्वाच्च दोषस्तथा हि दर्शयति ओम पंचवृत्तिर्मनोवद्व्यपदिश्यते ओम अणुश्च ओम ज्योतिराध्यधिष्ठानं तु ददामननात् ओम प्राणवता शब्दात् ओम तस्य च नित्यत्वात् ओम त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् ओम भेदश्रुतेः ओम वैलक्षण्याच्च ओम संज्ञामूर्तिक्लुप्तस्तु त्रिवृत्कृवत उपदेशात् ओम मांसादिभूमं यथा शब्दम् इतयोश्च ओम वैशेषात् तु तद्वारस्तद्वारः ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु द्वितीयाध्यायस्य चतुर्थः पादः श्रीगुरुभ्यो नमः हरिः ओम ओम तरन्तर प्रतिपत्तोरं हरि संपरिष्वक्तः प्रश्न निरूपणाभ्याम् ओम त्र्यात्मकत्वात् भूयस्त्वात् ओम प्राणगतेश्च ओम अज्ञादि गतिश्रुतेरितचेन्न भाक्तत्वात् ओम प्रथमे अश्रवणादितचेन्न ताएव ह्युपपत्तेः ओम अश्रुतत्वादितचेन्न इष्टादिकारिणां प्रतीतेः ओम भाक्तं वा अनात्मवित्वात् तथा हि दर्शयति
ओम कृतात्ययनेनुशयवान् दृष्टस्पतिभ्याम् ओम यथेतम् अनेवञ्च ओम चरणादिचिन्न तदुपलक्षणार्थेति काष्णाजिनिः ओम अनर्थक्यमिति चेन्न तरपेक्षत्वात् ओम सुकृतदुष्कृते एवेतु बाधरिः ओम अनिष्टादिकारिणामपि च श्रुतम् ओम संयमने त्वनुभूयेतरेषाम् आरोहावरोः तद्दर्शनात् ओम स्मरन्ति च ओम अभिसप्ता ओम तत्रापि च तद्व्यापारविरोधः ओम विद्याकर्मणोरितिषु प्राक्प्रकृतत्वात् ओम न तृतीये तदोपलब्धेः ओम स्मर्यतेऽपि च लोके ओम दर्शनाच्च ओम तृतीये शब्दावरोधः संशोकजस्य ओम स्मरणाच्च ओम तत्स्वाभाव्यापत्तिरुपपत्तेः ओम नातिचरेण विशेषात् ओम अन्याधिष्ठिते पूर्वपदभिलापात् ओम अशुद्धमिति चेन्न शब्दात् ओम रेतसिज्ञो गोथा ओम योनेः शरीरम् ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु तृतीयाध्यायस्य प्रथमपादः ओम सन्धे सृष्टिराहि ओम निर्मातारं चैके पुत्रादयश्च ओम मायामात्रं तु कार्त्स्नेन अनभिव्यक्तस्वरूपत्वात् ओम सूचकक्षे श्रुतेराचक्षते च तद्विदः ओम पराविद्यानात्तु तिरोहितं ततोह्यस्य बन्धविपर्ययो ओम देहयोगाद्वासोऽपि ओम तदभावो नाडीषु तच्छ्रुतेरात्मनिः ओम अतः प्रमोदोऽस्मात् ओम स एव च कर्मानुस्मृतिशब्दविधिभ्यः ओम मुग्धे अर्थसम्पत्तिः परिशेषात् ओम नस्थानतोऽपि परस्य उभयलिङ्गं सर्वत्र हि ओम न भेदादिति चेन्न प्रत्येकमतद्वचनात् ओम अपि चैवमेके ओम अरूपवदेव हि तत्प्रधानत्वात् ओम प्रकाशवच्च अवैयर्थ्यम् ओम आह च तन्मात्रम् ओम दर्शयति चातोऽपि स्मर्यते ओम अतएव च उपमा सूर्यकादिवत् ओम अम्बुवत् अग्रहणात्तु न तथात्वम् ओम वृद्धिख्रासभात्वम् अन्तर्भावात् उभयसामञ्जस्यादेवम् ओम दर्शनाच्च ओम प्रकृतितावत्वम् हि प्रतिषेधति तो ब्रवीति च भूयः ओम तदव्यक्तमाह हि ओम अभिसंराधने प्रत्यक्षानुमानाभ्याम् ओम प्रकाशवच्च वैशेष्यम् ओम प्रकाशस्य कर्मण्यभ्यासात् ओम अतोऽनन्तेन तथा हि लिङ्गम् ओम उभयोपदेशात् हि कुण्डलवत् ओम प्रकाशाश्रयवद्वा तेजस्वात् ओम पूर्ववद्वा ओम प्रतिषेधाच्च ओम परमतस्येतून्मान सम्बन्ध भेदोपदेशेभ्यः ओम दर्शनात् ओम बुद्ध्यर्थः पादवत् ओम स्थान विशेषात् प्रकाशादिवत् ओम उपपत्तेश्च ओम तथान्यत् प्रतिषेधात् ओम अनेन सर्वगतत्वम् आयामय शब्दादिभ्यः ओम फलमत उपपत्तेः ओम श्रुतत्वाच्च ओम धर्मं जैमि नृत एव ओम पूर्वन्तु बादरायणो हेतु विपदेशात् ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु तृतीयाध्यायस्य द्वितीयपादः ओम सर्ववेदान्त प्रत्ययं चोदनाद्य विशेषात् ओम भेदान्नेति चेत् एकस्यामपि ओम स्वाध्यायस्य तथात्वेन समाचारेऽधिकाराच्च ओम तलिलवच्च तन्नियमः ओम दर्शयति च ओम उपसंहारोऽर्था भेदात् विशेषवत् समाने च ओम अन्यथात्वं च शब्दादिति चेन्ना विशेषात् ओम नवा प्रकरण भेदात् परोपदीयस्त्वादिवत् ओम संज्ञातश्चेत् तदुक्तम् अस्ति तदपि ओम प्राप्तेश्च समञ्जसम् ओम सर्वा भेदादन्यत्रेमे ओम आनन्दालय प्रधानस्य ओम प्रियशरस्वाद्य प्राप्तिः उपचयापयो हि भेदे ओम इतरे तु अर्थसामान्यात् ओम आध्यानाय प्रयोजनाभावात् ओम आत्मशब्दाच्च ओम आत्मगृहीतिः उत्तरात् ओम अन्वयादिति चेत् स्यात् अवधारणात् ओम कार्याख्यानादपूर्वम् ओम समानेवं चाभेदात् ओम सम्बन्धादेव अन्यत्रापि ओम नवा विशेषात् ओम दर्शयति च ओम संभति दिव्याप्त्यपि चातः ओम पुरुष विद्यायामपि च इतरेषाम् अनाम्नानात् ओम मेधाद्यर्थभेदात् ओम हानोत् उपायन शब्दशेषत्वात् कुशाच्छन्दस्तुत्युपगानवत्तदुक्तम् ओम ताम्पराये तर्तव्याभावात् ततः ख्यन्ये ओम छन्दत उभया विरोधात् ओम गतेः अर्थवत्वम् उभयतान्यथा हि विरोधः ओम उपपन्नस्तल्लक्षणार्थोपलब्धे लोकवत् ओम अनियमः सर्वेषाम् अविरोधः शब्दानुमानाभ्याम् ओम यावदधिकारम् अवस्थितिः आधिकारिकाणाम् ओम अक्षरधियान्त विरोधः सामान्य तद्भावाभ्याम् औपसदवतदुक्तम् ओम यदा मननात् ओम अन्तराभूतग्रामवत् इति चेत् तदुक्तम् ओम अन्यथा भेदानुपपत्तिः इति चेन् उपदेशवत् ओम यतिहारो विशंसन्तिः तदवत् ओम तैव हि सत्यादयः ओम कामात् इतरत्र तत्र च आयतनादिभ्यः ओम आदरादलोपः ओम उपस्थितेः तद्वचनात् ओम तन्निर्धारणार्थ नियमस्तद्दृष्टेः पृथग्य प्रतिबन्धः फलम् ओम प्रदानवरेव हि तदुक्तम्
ओम लिंगभूयस्वात् तद्धि बलीयस्तरपि ओम पूर्वविकल्प प्रकरणात् क्रियामानसवत् ओम अतिदेशाच्च ओम विद्येवतु निर्धारणात् ओम दर्शनाच्च ओम श्रुत्यादि बलीयस्त्वाच्च लबाधः ओम अनुबन्धादिभ्यः ओम प्रज्ञान्तर पृथक्त्वदृशिश्च तदुक्तम् ओम न सामान्यादपि उपलब्धे मृत्युवन्नहि लोकापत्तिः ओम परेण शब्दस्य ताद्विध्यम् भूयस्त्वात् तदबन्धः ओम एक आत्मन शरीरे भावात् ओम इतरेक तद्भाव भावित्वात् न तु उपलब्धिवत् ओम अंगावबद्धास्तु न शाकासै प्रतिवेदम् ओम मन्त्रादिबद्ध्वा विरोधः ओम भूम्नः क्रतुवज्जायस्त्वम् तथा च दर्शयति ओम नाना शब्दादिभेदात् ओम विकल्पो विशिष्टफलत्वात् ओम यत्काम्यास्तु यथा कामम् समुच्चयेरन् न वा पूर्वदेहे स्वभावात् ओम अंगेषु यथा श्रेयभावः ओम शिष्टेश्च ओम समाहारात् ओम गुणसाधारण्यश्रुतेश्च ओम नमा तत्सहभावश्रुतेः ओम दर्शनाच्च ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु तृतीयाध्यायस्य तृतीयपादः ओम पुरुषार्थोत शब्दादिति बादरायणः ओम शेषत्वात् पुरुषार्थवादो यथान्येष्विति जैमिनिः ओम आचार दर्शनात् ओम तच्छ्रुतेः ओम समन्वारम्भणात् ओम तद्वतो विधानात् ओम नियमाच्च ओम अधिकोपदेशात् बादरायणस्यैवं तद्दर्शनात् ओम तुल्यं तु दर्शनम् ओम असारवत्रिकी ओम विभागश्शतवत् ओम अध्ययनमात्रवतः ओम नाविशेषात् ओम सुतेऽनुपतिर्वा ओम कामकारेण चैके ओम उपवर्धम् च ओम ऊर्ध्वरेतुश्रुति शब्दैः ओम परामर्शम् जैमिनि ऋचोदना चापवतिः ओम अनुष्ठेयम् बादरायण साम्यश्रुतेः ओम इजिर्वा धारणवत् ओम स्तुतिमात्रमुपादानिति चेन्नापूर्वत्वात् ओम भावशब्दाच्च ओम पारिप्लवार्थाय चेन्न विशेषतत्वात् ओम तथा च एकवाक्योपबन्धात् ओम अतएव च अग्नीन्धनाद्यरपेक्षा ओम सर्वापेक्षा च यज्ञादिश्रुतेरश्ववत् ओम शबलमाद्यपेतः स्यात् तथापि तु तद्विधेः तदङ्गतया तेषामनुष्ठेयत्वात् ओम सर्वान्नानुपतिश्च प्राणात्ते तद्दर्शनात् ओम अपाधाच्च ओम अपि स्मर्यते ओम शब्दश्चातो कामचारे ओम हितत्वाच्च आश्रमकर्मापि ओम सहकारित्वेन च ओम सर्वथापि तु ते उभयलिङ्गात् ओम अनभिभवञ्च दर्शयति ओम अन्तराच्चापि तद्दृष्टेः ओम अपि स्मर्यते ओम विशेषानुग्रहञ्च ओम मतस्पितरज्जायो लिङ्गाच्च ओम तद्भूतस्तु तद्भावो जैमिनेरपि नियमा तद्रूपाभावेभ्यः ओम न चाधिकारिकमपि कथनानुमानात् तदयोगात् ओम उपपूर्वमपि इत्येके भावशमनवत् तदुक्तम् ओम बहिस्तु उभयतापि स्मृतेः आचाराच्च ओम स्वामिनः फलश्रुतेः चात्रेयः ओम आतिज्यम् इत्यौडलोमिः तस्मै परिक्रियते ओम सहकार्यन्तरविधिः पक्षेण तृतीयम् तत्त्वतो विद्यानिवत् ओम कृष्णभावात् गृहीणोपसंहारः ओम मौनवत् इतरेषामपि उपदेशात् ओम अनाविष्कुर्वन्नन्वयात् ओम ऐहिकम् अप्रस्तुत प्रतिबन्धे तद्दर्शनात् ओम एवं मुक्तिफला नियमः तदवस्थावधृतेः इति श्रीमत्कृष्णद्वैपायनकृत श्रीमद्ब्रह्मसूत्रेषु तृतीयाध्यायस्य तृतीयपादः श्रीगुरुभ्यो नमः हरिः ओम आवृत्तिः असकृतोपदेशात् ओम लिंगाच्च ओम आत्मेति तूपगच्छन्ति ग्राहयन्ति च ओम न प्रतीकेन हि सह ओम ब्रह्मधृतिः उत्कर्षात् ओम आदित्यादमर्यश्चाङ्गोपपत्तेः ओम आसीन संभवात् ओम ध्यानाच्च ओम अचलत्वं चापेक्ष्य ओम स्मरन्ति च ओम यत्रैकाग्रता तत्र विशेषात् ओम आप्रायणा तत्रापि हि दृष्टम् ओम तदधिगम उत्तरपूर्वाघयोः अश्लेष विनाशो तद्व्यपदेशात् ओम इतरस्यापि एवम् असंश्लेषपाते तु ओम अनारब्धकार्ये एव तु पूर्वे तदवधेः ओम अग्निहोत्रादितु तत्कार्या एव तद्दर्शनात् ओम अतोऽन्यदपि इत्येकेषामुभयोः ओम यदेव विद्येति ओम भोगेन तु इतरे क्षपयित्वा सम्पत्स्यते इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु चतुर्थाध्यायस्य प्रथमपादः ओम वाङ्मनसि दर्शनाच्छब्दाच्च ओम अतएव च सर्वाण्यनो ओम तन्मनः प्राण उत्तरात् ओम सोऽध्यक्षे तदुपगमादिभ्यः ओम भूतेषु तच्छ्रुतेः ओम नैकस्मिन् दर्शयतो हि ओम समना च असरति उपक्रमात् वृतत्वं चानुपोष्या ओम तदपीतेः संसारोपदेशात् ओम सूक्ष्मं प्रमाणतश्च ततोपलब्धेः ओम नोपमर्देनातः ओम अस्यैव च उपपत्तेरूष्मा ओम प्रतिषेधादितेन शारीरात् ओम स्पष्टोऽह्येकेषाम्
ओम स्मर्यते च ओम तानि परे तदाख्याः ओम अविभागो वचनात् ओम तदोकोग्रज्वलनम् तत्प्रकाशितद्वारो विद्या सामर्थ्यात् तच्छेषगति अनुस्मृतियोगाच्च हार्दानुगृहीतः शताधिकया ओम रश्मिनुसारी ओम निशे नेति चेन्न सम्बन्धात् ओम यावद्देह भावित्वा दर्शयति च ओम अतश्चायनेति हि दक्षिणे ओम योगिनः प्रतिस्मर्येते स्मार्ते चैते इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु चतुर्थाध्यायस्य द्वितीयः पादः ओम अस्यराजना तत्प्रथितेः ओम वायुशब्दाद् विशेषविशेषाभ्याम् ओम तटितोऽधिवर्णसम्बन्धात् ओम आदिवाहिकस्तल्लिङ्गात् ओम उभयव्यामोह तत्सिद्धेः ओम वैद्युतेनैव ततस्तच्छ्रुतेः ओम कार्यम् वादिरतस्य कत्युपपत्तेः ओम विशेषतत्वाच्च ओम सामीप्यात्तु तद्व्यपदेशः ओम कार्यात्ये तदध्यक्षेण सह तः परमभिधानात् ओम स्मृतेश्च ओम परम जैमिनिर्मुख्यत्वात् ओम दर्शनाच्च ओम नचकार्ये प्रतिपत्त्यभिसन्धिः ओम अप्रतीकालम्बनान्नयतीति बादरायणः उभयता च दोषात् तत्कृतश्च ओम विशेषं च दर्शयति ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु चतुर्थाध्यायस्य तृतीयः पादः ओम संपद्या विहाय स्वेन शब्दात् ओम मुक्तः प्रतिज्ञानात् ओम आत्मा प्रकरणात् ओम अविभागेन दृष्टत्वात् ओम ब्राह्मेण जैमिनिः उपन्यासादिभ्यः ओम चितिमात्रेण तदात्मकत्वादित्योटलोमिः ओम एवमपि उपन्यासात् पूर्वभावाद् विरोधं बादरायणः ओम संकल्पारेव तत्श्रुतेः ओम अतएव च अनन्याधिपतिः ओम अभावं बाजिराह्येवम् ओम भावं जैमिनिः विकल्पाम्नानात् ओम द्वादशावत् उभयविदं बादरायणोतः ओम तन्वभावे सन्धिवदुपपत्तेः ओम भावे जागृतवत् ओम प्रदीपवत् आवेशस्तथा हि दर्शयति ओम स्वाप्य सम्पत्त्यो अन्यतरापेक्षम् आविष्कृतं हि ओम जगद्व्यापारपद्यम् ओम प्रकरणात् असन्निहितत्वाच्च ओम प्रत्यक्षोपदेशादितेन आधिकारिकमण्डलस्थोक्तेः ओम विकारावर्ति च तथा हि दर्शयति ओम स्थितिमः दर्शयतश्चैवं प्रत्यक्षानुमाने ओम भोगमात्र साम्यलिङ्गाच्च ओम अनावृत्तिशब्दात् ओम इति श्रीमत्कृष्णद्वैपायनकृत ब्रह्मसूत्रेषु चतुर्थाध्यायस्य चतुर्थः पादः यः सर्वगुणसम्पूर्णः सर्वदोषविवर्जितः प्रियतां प्रीतेवालं विष्णुर्मे परमस्वरुत् श्रीकृष्णार्पणमस्तु श्रीमध्वेशार्पणमस्तु अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः विष्णवे नमः हरिः ओम्।